श्री सरस्वती सरसशान्ति सुधारसस्तोत्रम् सकलमङ्गलवृद्धिविधायिनी सकलसद्गुणसन्ततिदायिनी सकलमञ्जुलसौख्यविकाशिनी हरतु मे दुरितानि सरस्वती अमर दानवमानवसेविता जगति जाड्यहराश्रुतदेवता विशदपक्षविहङ्गविहारिणी हरतु मे दुरितानि सरस्वती प्रवरपण्डितपुरुषपूजिता प्रवरकान्तिविभूषणराजिता प्रवरदेहविभाभरमण्डिता हरतु मे दुरितानि सरस्वती सकलशीतमरीचिसमानना विहितसेवकबुद्धिविकाशना धृतकमण्डलू पुस्तकमालिका हरतु मे दुरितानि सरस्वती सकलमानस संशयहारिणी भवभवोर्जितपापनिवारिणी सकलसद्गुणसन्ततिधारिणी हरतु मे दुरितानि सरस्वती प्रबलवैरिसमूहविमर्दिनी नृपसभादिषु मानविवर्धिनी नत जनोदत सङ्कटभेदिनी हरतु मे दुरितानि सरस्वती सकलसद्गुणभूषितविग्रह निज विशदवस्त्रधरा विशदद्युती हरतु मे दुरितानि सरस्वती भवदावानलशान्ति तनूनपार्थितकरैकृतिमन्त्रकृतकृपा भविकचित्तविशुद्धविधायिनी हरतु मे दुरितानि सरस्वती तनुभृतां जडतामपहृत्यया विबुधतां ददते मुदितार्चया मतिमतां जननीतिमतात्र सा हरतु मे दुरितानि सरस्वती सकलशास्त्रपयोनिधिनौ परा विशदकीर्ति ङ्गितमे हरा हरतुमे हरतु मे दुरितानि सरस्वती इत्थं श्रीश्रुतदेवता भगवती विद्वज्जनानां प्रसू सम्यग्ज्ञानवरप्रदा घनतमो निर्नाशिनी देहिना श्रेयः श्रीवरदायिनी सुविधिना सम्पूजिता संस्तुता दुष्कर्माण्यप्रहृत्य मे विदधताम् सम्यक् श्रुतं सर्वदा इति चिरन्तनाचार्यविरचित सुधारसस्तोत्रम्